हरि ओम। विश्वं विष्णुर्वषट्कारो भूत भव्य भवत् प्रभु भूतकृत भूत भृद्भावो भूतात्मा भूत भावनः भूतात्मा परमात्मा च मुक्ता नाम परमा गतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञो अक्षर एव च योगो योग विदाम नेता प्रधान पुरुषेश्वरः नारसिंह वपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः सर्वः शिवस्थाणुः भूतादिर्निधिरव्ययः संभवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभूः शंभुरादित्यः पुष्कराक्षो महास्वनः अनादि निधनो धाता विधाता धातोरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो अम्रप्रभुः विश्वकर्मा मनुस्त्वष्टा स्थविष्ठः स्थविरो ध्रुवः अग्राह्यः शाश्वतः कृष्णो लोहिताक्षः प्रतर्दनः प्रभूत स्त्रीककुबधाम पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान् सुरेशः शरणं शर्म विश्वरेताः प्रजाभवः अह संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः वृषाकपिर्मीयात्मा सर्वयोग विनिःसृतः वसुर्वसुमनाः सत्यः समात्मा सम्मितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरावभ्रुर्विश्वयोनिः शुचिश्रवाः अमृतः शाश्वतः स्थाणुः वरारोहो महातपाः सर्वगः सर्वविद्भानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदांगो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्विहुवः चतुर्दंष्ट्रश्चतुर्भुजः भ्राजिष्णोर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुः अमोघः शुचिरुर्जितः अतीन्द्रः संग्रह सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाधुतिः अनिर्दिश्वपुः श्रीमान् अमेयात्मा महादृध्रे महेश्वासो महीभर्ता श्रीनिवासः सतां गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दम्नो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः अमृतः सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिः गुरुतमो धाम सत्यः सत्यः पराक्रमः निमिषो अनिमिषः त्रग्वी वाचस्पतिरुदारधीः अग्रणैर्ग्रामणैः श्रीमान् न्यायो नेता समीरणः सहस्त्रमूर्धा विश्वात्मा सहस्राक्षः सहस्त्रपात् आवर्तनो निवृतात्मा संवृतः संप्रमर्दनः अह संवर्तको वहनिः अनिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वधृग् विश्वभुग्विभुः सत्कर्ता सत्कृतः साधुर्जैनुर्नारायणो नरः असंख्येयो अप्रमेयात्मा विशिष्टः शिष्टकृच्छुचिः सिद्धार्थः सिद्धसंकल्पः सिद्धिदः सिद्धिसाधनः वृषाहि वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः शिपिविष्टः प्रकाशनः ओजस्तेजो द्युतिधरः प्रकाशात्मा प्रतापनः ऋद्धः स्पष्टाक्षरो मंत्रः चन्द्रांशुर्भास्करद्युतिः अमृतांशुद्भवो भानुः शशबिन्दुः सुरेश्वरः औषधं जगतः सेतुः सत्यधर्म पराक्रमः भूत भव्य भवन्नाथः पवनः पावनो नलः कामः काम कृतकान्तः कामः कामप्रदः प्रभुः युगादि कृतयुगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्दजित् इष्टो विशिष्टः शिष्टिष्टः शिखण्डी नहुषो वृषः क्रोधः क्रोध कृतकर्ता विश्वबाहुर्महीधरः अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः अपाम्निधिरधिष्ठानम् अप्रमतः प्रतिष्ठितः स्कंदः स्कंदधरो धुर्यो वर्दो वायुवाहनः वासुदेवो बृहद्भानुः आदिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरः शौरिर्जनेश्वरः अनुकूलः शतावर्तः पद्मे पद्मनिभेक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृत्
महर्धिरुद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलः शर्भो भीमः संयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सः महीधरो महाभागो वेगवान् मिताशनः उद्भवः शोभनो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानः स्थानदो ध्रुवः परिर्धिः परम स्पष्टः तुष्टः पुष्टः शुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्म विदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुर्धोक्षजः ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारः स्थावरस्थाणुः प्रमाणं बीजम् अव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्वेणः स्थविष्ठोभुर्धर्मयूपो महामखः नक्षत्रनेमिर्नक्षत्री क्षमः क्षामः समीहनः यज्ञ इज्यो महेज्यश्च क्रतुः सत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञानमुत्तमं सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनः स्ववशो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मकुब्धं कृद्धर्मे सदसतक्षरमक्षरम् अविज्ञाता सहस्रांशुः विधाता कृतलक्षणः गभस्तिनेमिः सत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरि दक्षिणः सोमपो अमृतपः सोमः पुरोजित पुरुषोत्तमः विनयो जयः सत्यसन्धो दाशार्हः सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्भो निधिरन्तरात्मा महोदधिशयोऽन्तकः अजो महार्हः स्वाभाव्यो जिता मित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षिः कपिलाचार्यः कृतज्ञो मेदनीपतिः त्रिपद स्त्रीदशाध्यक्षो महाशृंगः कृतान्तकृत महावराहो गोविन्दः सुषेणः कनकांगदी गुह्यो गभीरो गहनो गुप्तश्चक्र गदाधरः वेदः स्वांगो अजितः कृष्णो दृढ़ः संकर्षणो वच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः सुधन्वा खण्ड परशुर दारुणो द्रविणप्रदः दिविस्पृक् सर्वदृग्व्यासो वाचस्पतिरयोनिजः त्रिसामा सामगः साम निर्वाणं भेषजं भिषक् संन्यासकृच्छमः शान्तो निष्ठा शान्तिः परायणं शुभांगः शान्तिदसृष्टा उमदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्तिनिवृतात्मा संक्षेप्ता क्षीं कृच्छवः श्रीवत्सवक्षः श्रीवासः श्रीपतिः श्रीमताम्बरः श्रीधः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमान् लोकत्रयाश्रयः स्वक्षः स्वङ्गः शतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्चिन्न संशयः उदीर्णः सर्वतः चक्षुः अनीशः शाश्वत स्थिरः भूषयो भूषणो भूतिः विशोकः शोकनाशनः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो अप्रतिरथः प्रद्युम्नो वित्तविक्रमः कालनेमि निहावीरः शौर्यः शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः कामदेवः कामपालः कामी कान्तः कृतागमः अनिर्दिश्वपुर्विष्णु वीरो अनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद् ब्रह्म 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 विवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मयज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यः स्तव्यप्रियः स्तोत्रं स्तुतिः स्तोतारणप्रियः पूर्णः पुरयिता पुण्यः पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमना हविः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्यपरायणः शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः भूतावासो वासुदेवः सर्वासुनीलयो नलः
दर्पः दर्प्तो दृप्तो दुर्धरो था पराजितः। विश्वमूर्तिर्महामूर्तिः दीप्तमूर्तिर्मूर्तिमान् अनेक मूर्तिरव्यक्तः शतमूर्तिः शताननः। एको नैकः सवहकः किं यत् तत्पदमनुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः। स्वर्णवर्णो हेमांगो वरांगश्चन्दनांगदी वीरः विस्मशून्यो घृताशीरश्चलश्चलः। अमानी मानदो मान्यो लोकस्वामे त्रिलोकधृक् सुमेधा मेधजो धन्यः सत्यमेधाधराधरः। तेजो वृषो द्युतिधरः सर्वशस्त्रभृताम्बरः। परग्रहो निग्रहो व्यग्रो नैकशृंगो गदाग्रजः। चतुर्मूर्तिश्चतुर्बाहुः चतुर्विहुवश्चतुर्गतिः चतुरात्मा चतुर्भावः चतुर्वेद विदेकपात्। समावर्तो निवृतात्मा दुर्जयो दुरतिक्रमः। दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहा। शुभांगो लोकसारंगः सुतंतु वर्धनः। इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः। उद्भवः सुंदरः सुंदो रत्ननाभः सुलोचनः। अर्को वाजसनः श्रृंगी जयन्तः सर्वविजयी। स्वर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः। महाहृदो महागर्तो महाभूतो महानिधिः। कुमदः कुंदरः कुंदः पर्जन्यः पावनोऽनिलः। अमृताशु अमृतवपुः सर्वज्ञः सर्वतोमुखः। सुलभः सुव्रतः सिद्धः शत्रुजिच्छत्रुतापनः। न्यग्रोधोदुम्बरो अश्वत्थश्चाणूरान्ध्रनिषूदनः। सहस्रार्चिः सप्तजिह्वः सप्तैधाः सप्तवाहनः। अमूर्तिरनघोऽचिन्तु भयकृद् भयनाशनः। अनुर्बृहत्क्रीशः स्थूलो गुणभृन्निर्गुणो महान्। अधृतः स्वधृतः स्वास्यः प्रागवंशो वंशवर्धनः। भारभृत् कथितो योगी योगीशः सर्वकामदः। आश्रमः श्रमणः क्षामः सुपर्णो वायुवाहनः। धनुर्धरो धनुर्वेदो दण्डो दमयितादमः। अपराजितः सर्वसहो नियन्ता नियमो यमः। सत्त्वान् सात्विकः सत्यः सत्यधर्मपरायणः। अभिप्रायः प्रियार्हूर्हः प्रियकृत् प्रीतिवर्धनः। विहाय सगतिर्ज्योतिः सुरुचिर्हुद्भुग्विभुः। रविर्विरोचनः सूर्यः सविता रविलोचनः। अनंतो हुद्भुग्भोक्ता सुखदो नैकजोग्रजः। अनिर्वेणः सदामर्षि लोकाधिष्ठानमद्भुतः। सनात सनातनतमः कपिलः कपिरव्ययः। स्वस्तितः स्वस्तिकृत् स्वस्ति स्वस्तिभुक् स्वस्ति दक्षिणः। अरौद्रः कुण्डली चक्रे विक्रमेर्जित शासनः। शब्दातिगः शब्दसः शिशिरः शर्वरीकरः। अक्रूरः पेशलो दक्षो दक्षिणः क्षमेणाम्बरः। विद्युत्तमो वीतभयः पुण्यश्रवण कीर्तनः। उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्नाशनः। वीरः रक्षणः सन्तु जीवनः पर्यवस्थितः। अनंत रूपो अनंत श्रीः जितमन्युर्भयापः। चतुरस्त्रो गभीरात्मा विदिशो व्यादिशो दिशः। अनादिर्भूर्भुगो लक्ष्मीः सुवीरो रुचिरांगदः। जननो जन जन्मादिर् भीमो भीम पराक्रमः। आधार निलयो धाता पुष्पहासः प्रजागरः। ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवः पणः। प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः। तत्त्वं तत्त्वविदेकात्मा जन्म मृत्यु जरातिगः। भूर्भुवः स्वस्त्रुस्तारः सविता प्रपितामहः। यज्ञो यज्ञपतिर्यज्वा यज्ञांगो यज्ञवाहनः। यज्ञभृद् यज्ञकृद् यज्ञ यज्ञभुग् यज्ञसाधनः। यज्ञान्तकृद् यज्ञगुह्यम् अन्मन्नाद एव च। आत्मयोनिः स्वयं जातो वैखानः सामगायनः। देवकी नन्दनः सृष्टा क्षितीशः पापनाशनः। शंखभृनन्दकी चक्री शारंग धन्वा गदाधरः। रथांग पाणिरक्षोभ्यः सर्वप्रहरणायुधः। वनमाले गदेशांगे शंखी चक्री च नन्दकी। श्रीमान् नारायणो विष्णुर्वासुदेवोऽभिरक्षतु। वनमाले गदेशांगे शंखी चक्री च नन्दकी। श्रीमान् नारायणो विष्णुर्वासुदेवोऽभिरक्षतु। वनमाले गदेशांगे शंखी चक्री च नन्दकी। श्रीमान् नारायणो विष्णुर्वासुदेवोऽभिरक्षतु।